हरि ओम सर्वेभ्य भागवत रसरसिकेभ्य सुप्रभातम् नमांसि भूयांसि शौनकादय हरिशयः सूतम् प्रार्थयन्ति यत् हे सूत त्वं भगवत कथाम आख्याहि किं कथयन्ति ते अथाख्याहि हरे धीमन अवितारे कथा शुभा लीला विदधतः स्वैरम् ईश्वरस्यात्ममायया ऋषयः कथयन्ति हे धीमन हे बुद्धिमान सूत सर्वसमर्थ है भगवान श्री कृष्ण है स्वैरम ईश्वरस्य आत्ममायया स्वैरम स्वच्छंदो भूत्वा ईश्वरस्य आत्ममायया एव लीला विदधतः अर्थात श्री कृष्ण है स्वयोग मायया एव स्वच्छंदो भूत्वा लीलाः क्रीडाः करोति अतः हे सूत हरेर धीमन अवतार कथाः शुभाः हरे हे भगवतः श्री कृष्णस्य अवतारस्य याः शुभाः कथाः सन्ति याः कल्याणकारिण्यः कथाः सन्ति ताः कल्याणकारिणीः शुभाः कथाः कृपया अस्मान् आख्याहि अथाख्याहि आख्याहि कथया इति अर्थात् भगवतः श्रीकृष्णस्य हरेः वा मङ्गलमयीः अवतारकथाः अस्मान् श्रावय वर्णय इत्यर्थः नमो नमः धन्यवादाः